विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रन्दन्न आसुव। नमो नमः सर्वेभ्यः। पददिने सर्वेषां विद्वज्जनानाम् उपकारार्थं सर्वेषां छात्राणां हितार्थम् एवं सर्वे जनानां संस्कृतज्ञानां कृते अहं निरुक्तशास्त्रस्य किञ्चित् परिचयदानं कर्तुम् इच्छामि। निरुक्तं केन विरचितं तर्हि अस्माभिः ज्ञायते। आचार्य यास्केन निरुक्तग्रन्थः विरचितोऽस्ति। अयं निरुक्तग्रन्थः वेदस्य एकम् अङ्गम् अस्ति। यथा वेदपुरुषस्य श्रोत्रनामकम् अङ्गं निरुक्तमस्ति। अत एव उच्यते निरुक्तं श्रोत्रमुच्यते। अंग्यते ज्ञायते अनेन तद् अंगम, अर्थात येन साधनेन किमपि ज्ञानं भवति तदेव अंगम इति उच्यते। अतएव तथापि इदम् अंतरेण मंत्रेषु अर्थप्रत्ययेन विद्यते। अर्थात अस्मिन् निरुक्तशास्त्रे किं वर्णितं तर्हि इदं निरुक्तशास्त्रं पठित्वा एव वैदिकमन्त्राणां वैदिकशब्दानां ज्ञानं भवति, अन्यथा तु ज्ञानं न भवति। अर्थात मंत्र अर्थकरणार्थं यद् साधनं तदेव निरुक्तं शास्त्रम् इति उच्यते। इदं निरुक्तशास्त्रं निघण्टोः उपरि भाष्यं विद्यते। अतएव वेदेषु आगताः ये क्लिष्टशब्दाः सन्ति ते एव क्लिष्टशब्दानाम् एकत्रीकरणं कृत्वा कोशः रचितः, तदेव ग्रन्थः निघण्टुग्रन्थः इति उच्यते। अधुना निघण्टोः कति विभागाः सन्ति तर्हि निघण्टोः 5 विभागाः सन्ति। ते विभागाः अध्यायरूपेण वर्णिताः सन्ति। अर्थात 5 अध्यायाः निघण्टोः वर्तन्ते। ते 5 अध्यायाः विभागत्रये विभक्ताः सन्ति। ते एव विभागाः अध्यायरूपेण प्रदर्शिताः सन्ति। अतएव येन प्रकारेण विभागाः दृश्यन्ते तर्हि प्रथमविभागे निघण्टोः अध्यायत्रयं नैघण्टुककाण्डम् अस्ति। द्वितीयविभागे चतुर्थ अध्याय नैगमकाण्ड अस्ति निघण्टोः। एवं पंचम तथा च अंतिम
काण्डं दैवतकाण्डमस्ति। अनेन प्रकारेण काण्डत्रयेषु पञ्च अध्यायाः विभक्ताः सन्ति। वस्तुतस्तु निरुक्तस्य 12 अध्यायाः सन्ति। अर्थात तेषु प्रथम अध्याय एवं द्वितीय अध्यायस्य प्रथमपाद आरभ्य एवं सपाद 1 अध्याय पर्यन्तमेव निरुक्तशास्त्रस्य प्रस्तावना वर्तते। तदनन्तरं द्वितीयाध्यायस्य द्वितीयपादतः तृतीय अध्याय अंतपर्यन्तं निघण्टोः प्रथम अध्याय त्रयस्योपरि भाष्यं विद्यते। अनेन कारणेन निरुक्तस्य यद् भागः निघण्टुकाण्ड इति उच्यते। निघण्टुकाण्डस्य चतुर्थाध्यायः तस्य विभागत्रयं कृत्वा आचार्य यास्केन एकः अध्यायः रचितः। चतुर्थः एवं पंचम एवं षष्ठाध्यायस्य रचना कृता वर्तते। अनेन प्रकारेण निरुक्तस्य चतुर्थोऽध्यायः, पंचमोऽध्यायः, षष्ठाध्यायः नैगमकाण्ड अध्यायाः इति अस्माभिः वक्तुम् अध्यायाः शक्यन्ते। एवं अन्तिम निघण्टोः पंचमोऽध्यायः, तस्योपरि आचार्येण निरुक्तस्य 6 अध्यायाः एवं सप्तम अध्यायतः 12 अध्यायपर्यन्तं रचना कृता वर्तते। तदेव निघण्टोः दैवतकाण्डम् इति उच्यते। अनेन प्रकारेण 12 अध्यायाः निघण्टोः उपरि 12 अध्यायेषु निघण्टोः व्याख्या भाष्यम् अस्माभिः विलोक्यते। अधुना निघण्टु नाम निरुक्तस्य प्रारंभिक सपाद 1 अध्याय प्रस्तावना, प्रथम अध्याये एवं द्वितीयाध्याये एवं तृतीयाध्याये निरुक्तस्य द्वितीय अध्यायस्य द्वितीय पादतः तृतीय अध्याय पर्यन्तं यः भागः तदेव निघण्टोः अध्याय प्रथम द्वितीय तृतीय अध्यायाः सन्ति। चतुर्थ अध्याये निरुक्तस्य चतुर्थ पंचम षष्ठ अध्यायत्रयं चतुर्थाध्याय वर्तते निरुक्तस्य। पंचम अध्याय निरुक्तस्य सप्तम अष्टम नवम दशम एकादश द्वादश एवं 6 अध्यायाः सन्ति। अनेन प्रकारेण 12 अध्यायाः निरुक्ते अस्माभिः विलोक्यते। अधुना निरुक्तशास्त्रस्य पंचविध प्रक्रिया का वर्तते। लिखितमस्ति वर्णागमो वर्णविपर्ययश्च द्वौ चापरो वर्णविकारनाशौ धातोस्तदर्थ अतिशयेन योगः तदुच्यते पंचविधं निरुक्तम्। अर्थात पंच प्रक्रिया, तासु प्रक्रियासु प्रथमा प्रक्रिया वर्णागमः, अर्थात अमुक नामपदस्य निर्वचनं प्रदर्शनावसरे
तस्य पदस्य सिद्धि करणावसरे यः कोऽपि वर्णस्य आगमः कर्तुम् इच्छति चेत् एवं अनिवार्यरूपेण यस्य कस्यापि वर्णस्य तत्र आगमः अर्थात् तत्र अधिकरूपेण तत्र प्रवेशः वर्णस्य कर्तुं शक्यते चेत् तदेव निरुक्तस्य शास्त्रस्य प्रथमा प्रक्रिया वर्तते वर्णागमः। उदाहरणार्थं भस्रज तस्मात् भरुजा शब्दः आगतः। अत्र उ नास्ति, प्रत्ययः पश्चात् आगतः उ आगमः अत्र भवति। अर्थात् वर्णस्य आगमनकरणार्थम् एव निरुक्तशास्त्रस्य आवश्यकता वर्तते। प्रथमा प्रक्रिया वर्णागम प्रक्रिया वर्तते। अधुना द्वितीया प्रक्रिया वर्णविपर्ययश्च। यस्य कस्यापि वर्णस्य सिद्धीकरणावसरे वर्णस्य क्रमे व्युत्क्रम कृत्वा यदि वर्णस्य अग्रे पृष्ठे स्थापयित्वा एवं व्युत्क्रमं कृत्वा अग्रे पृष्ठे वर्णस्य स्थापनं कृत्वा तदेव वर्णविपर्ययश्च इति द्वितीया प्रक्रिया वर्तते। अर्थात् अत्र हस्तधातु वर्तते, कस् धातु वर्तते, कस् तस्मात् धातुतः सिकता पदस्य सिद्धिर्भवति। सिकता शब्दस्य उत्पत्ति कस्मात् धातोः जाता तर्हि कस् धातुतः सिकता शब्दस्य उत्पत्तिर्जाता वर्तते। तदनन्तरं पृष्ठे स वर्णः आगतः, अतएव क पृष्ठे गतः। अनेन प्रकारेण वर्णविपर्ययः जातः, तेन कारणेन सिक्कता इति तत्र सिद्धं भवति। अधुना तृतीया या प्रक्रिया वर्तते वर्णविकारः। यस्य कस्यापि पदस्य सिद्धीकरणावसरे तस्य निर्वचनकरणावसरे यस्य कस्यचित् वर्णस्य परिवर्तनं कृत्वा तस्य वर्णस्य स्थाने द्वितीयवर्णस्य स्थापना करणम् इत्येव वर्णविकारः इति अस्माभिः उच्यते। इदमेव कार्यं निरुक्तशास्त्रं करोति। अधुना एकं दृष्टान्तम् अस्माभिः विलोक्यते। बिद् धातु वर्तते, तस्मात् बिन्दु इति शब्दः संजातः। अत्र विकर अर्थः तत्र परिवर्तनं जायते। यथा दुग्धस्य दधि भवति, बिद् धातु भ तत्र अस्माभिः विलोक्यते, किन्तु बकारस्य स्थाने बकारः अस्माभिः विलोक्यते। अतएव बकारे स्थाने बकारः संजातः इति हेतोः अत्र वर्णविकारः जातः इति अस्माभिः विलोक्यते। एवमेव वकारस्य स्थाने बकारः, अतएव बिंदु बिद् धातुतः बिंदु शब्दः वर्णविकार
कृत्वा अस्माभिः बिन्दुशब्दः सङ्गृह्यते। अनेन प्रकारेण अस्मिन् शास्त्रे निरुक्तशास्त्रे वर्णविकारस्य प्रक्रिया अपि तृतीया प्रक्रिया वर्णिता अस्ति। अधुना चतुर्था प्रक्रिया अस्माभिः विलोक्यते वर्णनाशः। वर्णनाशः यस्य कस्यापि पदस्य सिद्धीकरणावसरे वर्णनाशं कृत्वा मध्यवर्णस्य स्थाने आवश्यकता यस्य कस्यापि अस्ति चेत् मध्यवर्णस्य नाशं कृत्वा तत्स्थाने निरुक्तशास्त्रं यत्किमपि अन्यवर्णस्य स्थापना क्रियते सा एव चतुर्था प्रक्रिया वर्तते, वर्णनाशः। अधुना दृष्टान्तरूपेण प्रदत्तः प्रदत्तम् इति शब्दः वर्तते। अत्र मध्ये वर्णस्य नाशं कृत्वा प्रत्तं तादृशवर्णस्य सिद्धिर्भवति। मध्ये दकारस्य नाशं कृत्वा प्रत्तं पदम् अत्र आगतमस्ति। अत एव वर्णनाशः तकारस्य नाशः एवं दकारस्य नाशः दकारस्य नाशं कृत्वा प्रत्तं तादृशः शब्दः अत्र सिद्ध्यते। अधुना पंचमा या प्रक्रिया धातोस्तदर्थातिशयेन योगः। यस्य कस्यापि वर्णस्य निर्वचनकरणावसरे योग्या प्रकृति एवं प्रत्ययस्य विभाजनं शक्यं नो चेत् तस्मिन् स्थाने पदस्य अर्थं गृहीत्वा तदनुकूलं धातुं स्वीकृत्य एव कल्पनां कृत्वा यस्य कस्यापि पदस्य स्वीकारं कृत्वा धातोः ध्वनौ न कोऽपि भेदः अस्माभिः विलोक्यते तदा तत्र तादृशः शब्दः अस्माभिः स्वीक्रियते। इयं प्रक्रिया धातु अर्थेन सह पदार्थेन सह अतिशय साम्यम् अस्ति चेत् तस्य अर्थस्य तस्य पदस्य स्वीकारः अस्माभिः क्रियते। धातुतः अर्थस्य येन केन प्रकारेण सम्बन्धो भवतु, अर्थः भिन्नः धातु भिन्नः तद् अपि न प्रचलति, किन्तु उभयोः धातु अर्थयोर्मध्ये साम्यमस्ति चेत् सम्बन्धः अस्ति चेत् तदा अवश्यमेव ग्राह्यः शब्दः। अधुना दृष्टान्तरूपेण यस्य कस्यापि एकस्य नाम गृहीत्वा तस्य निर्वाचन अस्माभिः क्रियते। अधुना एकः शब्दः अस्माभिः गृह्यते हस्तः। तेषु शब्देषु हस् धातु विद्यते। एवं निर्वचनकरणावसरे धातोः नामधातोः मध्ये कः सम्बन्धः, तर्हि सम्बन्धः वर्तते हननार्थम् अग्रे आगच्छति इति हेतोः तस्य नाम हस्तः इति हस् धातुतः हस्तः शब्दः समुत्पन्नः। अधुना निरुक्तशास्त्रम् अर्थात् किम्?
तो निरुक्तं पदविभाग मंत्रार्थः देवता निरूपणार्थं शास्त्रं तदेव निरुक्तशास्त्रम् इति उच्यते। अत्र पदचतुष्टयमस्ति। नाम, आख्यात, उपसर्ग अर्थात निपात एवं पदविभाग। निर्वाचनं दत्वा नामार्थ ज्ञानार्थं नामार्थ ज्ञानं कृत्वा मंत्रार्थ केन प्रकारेण कर्तुं वयं शक्नुमः, एवं अस्य मंत्रस्य कः देवता तस्य निराकरणं निरूपणं यः यत् शास्त्रं करोति तदेव शास्त्रं निरुक्तशास्त्रम् इति उच्यते। पुनश्च अग्रे निरुक्तशास्त्रं नाम किम् इत्यस्मिन् विषये कथयति यास्काचार्यः। अर्थावबोधे निरपेक्षतया पदजातं यत्रोक्तं तदेव निरुक्तम्। अर्थात जातं तस्य अर्थः समूहः, पदजातम् अर्थात पदानां समूहः। यथा उच्यते छात्रजातं जातं, वृक्षजातं। जात अर्थात जातम् अर्थात समूहः, पदस्य समूहः। यत्र पदस्य समूहः उक्तः तदेव निरुक्तम् इति उच्यते। अर्थात प्रकृति प्रत्ययस्य विभाजनं यस्य कस्यापि अपेक्षां विना यत्र यत्र पृथ्वीवाचक शब्दः वर्तते तत्र पदसमूहः अस्माभिः स्वीक्रियते। अर्थात यत्र नाम पदस्य अर्थ कृतः तदेव शास्त्रं निरुक्तशास्त्रम् इति उच्यते। यस्य कस्यापि पदस्य अर्थबोधकरण कारयति, यस्य कस्यापि अपेक्षां विना व्याकरणस्य अपि अपेक्षां विना न कस्यापि सहायं गृहीत्वा शब्दसमूहस्य एकत्रीकरणं कृत्वा यस्य शब्दस्य अर्थः करोति तदेव निरुक्तं शास्त्रम्। उदाहरणार्थं गौ, क्ष्मा, ज्या अनेन प्रकारेण पदगणनां कृत्वा अन्ते कथितं यत् इति 21 पृथ्वी वा गौ नामानि। अर्थात पर्यायवाची शब्दानाम् एकत्रीकरणं कृत्वा एवं निरुक्तं कथयति यत् एते शब्दाः इत्थम् अर्थवाचकाः सन्ति। अर्थात पृथ्वी अथवा गौवाचक शब्दः। नामपदस्य निर्वाचनं शास्त्रम् इति निरुक्तशास्त्रं वर्तते। निर्वचनं नाम किं? तर्हि निःशेषेण वचनं निर्वचनं। यस्य कस्यापि पदस्य पूर्णरूपेण शब्दात्मकरूपेण अर्थात्मकरूपेण वा निरूपणं निर्वचनं करोति, निर्वचनकरणावसरे या कापि प्रक्रिया कार्यं करोति तर्हि निर्वचनस्य 4 पादाः सन्ति। यथा प्रथमपादः नामपदस्य अर्थः विलोकनीयः, अर्थस्य परीक्षा कर्तव्या। यथा शब्दपाचकः, शब्दः वर्तते पाचकः, पाचकः
इति तु शब्दस्य अर्थः यः पाकं करोति स एव पाचकः। अधुना तस्य शब्दस्य पाचकशब्दस्य विलोकनम् अस्माभिः क्रियते तस्मात् धातुतः निष्पन्नः। तर्हि द्वितीया प्रक्रिया धातु कस्मात् धातुतः शब्दः निर्गतः। तर्हि शब्देषु पच धातु वर्तते, अतः एव पच धातुतः पाचकशब्दः निर्गतः। अधुना तृतीया प्रक्रिया अस्माभिः विलोक्यते यस्मात् धातुतः निष्पन्नः शब्दः तस्य अर्थः प्रदर्शनीयः। अर्थात् पच धातु वर्तते, तस्य अर्थः पाचयति स एव पाचकः। अर्थात् यः पाचयति, पाकं पाचयति स एव पाचकः। तस्य अर्थः अस्माभिः ज्ञातः। अधुना लोकप्रसिद्ध अर्थः कः? तर्हि तस्मात् धातुतः तस्य अर्थस्य संलग्नता केन प्रकारेण भवति। अतः एव धातुतः अर्थस्य संलग्नता करणावसरे पचति इति पाचकः, यः पाचयति पाकः स एव पाचकः। अनेन प्रकारेण एकस्य एव शब्दस्य निर्वचनस्य चतस्रः इयं निर्वचनप्रक्रियाः सन्ति। एताः चतस्रः प्रक्रियाः निर्वचनस्य सन्ति। एवमेव द्वितीयम् उदाहरणम् अस्माभिः विलोक्यते चेत् नामपदस्य अर्थः प्राक् अस्माभिः विलोक्यते। तर्हि शब्दः वर्तते गौ, तस्य अर्थः गुर्जरभाषायां गाय इति उच्यते। अधुना द्वितीया प्रक्रिया, तर्हि कस्मात् धातुतः अयं शब्दः समुत्पन्नः? तर्हि गम धातुतः निष्पन्नोऽयं शब्दः गौ। तृतीया या प्रक्रिया, तस्य अर्थः अस्माभिः प्रदर्शनीयः। धातुतः निष्पन्नः यः शब्दः तस्य अर्थः कः? तर्हि गम धातुतः निष्पन्नः गौ शब्दः तस्य अर्थः गच्छति इति गौ। गमनं यः करोति, यः परिभ्रमति सा एव गौ। अधुना लोकप्रसिद्ध अर्थे तस्य संलग्नता केन प्रकारेण भवति? तर्हि गच्छति इति गौ, यः गच्छति ग्रासं चरणावसरे यः गच्छति अग्रम चरन्तीनाम् औषधीनां वने वने इति उच्यते। अतएव चरति गच्छति चरणार्थम् इति गौ, गच्छति इति गौ। अनेन प्रकारेण प्रसिद्ध अर्थे संलग्नता कर्तव्या। अनेन प्रकारेण एताः एव प्रक्रियाः निर्वचनस्य वर्तन्ते। अधुना निर्वचनशास्त्रस्य वार्ताद्वयम् अस्माभिः विलोकनीया। अपहितस्य अर्थस्य परोक्षवृत्तौ अतिपरोक्षवृत्तौ वा शब्दे निष्कृष्य विगृह्य वचनं निर्वचनम्। अर्थात परोक्षवृत्ति व अतिपरोक्षवृत्ति युक्ताः ये शब्दाः सन्ति ते पदे निहिताः वा पदे अलक्षिताः। ते अलक्षिताः शब्देषु अर्थम् आकृष्य
अर्थस्य भिन्नकरणं तदेव निर्वचनम् इति उच्यते। अधुना एकः पुनः प्रक्रिया चतस्राः अस्माभिः विलोक्यते। नामपदस्य अर्थः कः? उदाहरणार्थं शब्दः अस्माभिः चितः, हस्तः। एवं अतः कस्मात् धातुतः हस्तः शब्द निर्गतः? तर्हि हन् धातुतः निष्पन्नोऽयं शब्दः हस्तः। तृतीया प्रक्रिया, यस्मात् धातुतः निर्गतः शब्दः तस्य अर्थः कः भवति? हन् धातुतः अर्थः भवति ताडनम् अर्थात् हननम्। अधुना प्रसिद्ध अर्थे तस्य संलग्नता कथं भवति? तर्हि आसु हन्ति इति हस्तः शीघ्रमेव हननार्थम् उद्युक्तः भवति, तादृशः हस्तः अर्थात् शीघ्रमेव ताडनार्थं सज्जो भवति, स एव हस्तः शब्दः। अनेन प्रकारेण निर्वचनम् अस्माभिः विलोकितम्। अधुना प्रत्यक्षवृत्ति, परोक्षवृत्ति, अतिपरोक्षवृत्ति। तर्हि परोक्षवृत्ति नि धन गम प्रेरक, परोक्षवृत्ति तो निगंतु एवं अतिपरोक्षवृत्ति निघंटु। परोक्षवृत्ति एवं अपरोक्षवृत्ति युक्ताः शब्दाः ये सन्ति तेषु शब्देषु अलक्षितः अर्थः भिन्नं कृत्वा आकृष्य तस्य अर्थः करोति, तदेव निर्वचनम् इति उच्यते। अधुना वृत्तित्रयं परोक्षवृत्ति, परोक्षवृत्ति, अतिपरोक्षवृत्ति। केन प्रकारेण अर्थस्य निष्कासनं करोति? तर्हि आचार्य सायणस्य मतमस्ति एकैकस्य पदस्य संभविताः अवयवार्थाः यः निःशेषेण उच्यते तत् निरुक्तम्। अनेन प्रकारेण पदेषु संभवितार्थाः ये सन्ति, संभवित अवयवार्थाः ये सन्ति, तत्र निःशेषरूपेण ये कथिताः सन्ति तदेव निरुक्तम् इति उच्यते। अधुना पुनः प्रक्रिया या चतस्राः सन्ति निर्वचनस्य इति पुनः अस्माभिः विलोक्यते। प्रथमा प्रक्रिया समुद्रवत्यस्मादापः। समुद्र शब्द अस्माभिः स्वीक्रियते। समुद्रः अर्थात् उदधि, वारिधि इति अस्माभिः पर्यायवाची शब्दाः ज्ञायते, शब्दाः अस्माभिः स्वीक्रियते। अधुना समुद्रः कस्मात् इति अत्र यास्काचार्यः चतस्राः प्रक्रियाः निर्वाचनस्य ताः प्रक्रियाः यास्काचार्याः प्रदर्शयन्ति। यथा समुद्रवन्त्यस्मादापः, समुद्रवन्ती यस्मादापः, सम उत द्रव धातु वा द्रु धातुतः निर्गतः समुद्रः समुद्रशब्दः। समभिद्रवन्त्येनामापः अर्थात् अभिद्रवन्ति, सम उपसर्गपूर्वकम्, अभि उपसर्गपूर्वकम्, आपः एनम् आपः अर्थात् नदीनां
जलम येन सविधे गच्छति द्रवति तदेव समुद्रः। सम्मोदन्ते अस्मिन् भूतानि इति समुद्रः। सम उपसर्ग मोदन्ते अस्मिन् भूतानि अर्थात जनाः समुद्रं विलोक्य आनन्दिताः भवन्ति, अतएव समुद्रः इति निर्वचनं प्रदत्तम्। अग्रे निर्वचनं यच्छति समुद्रस्य। समुदको भवति, सम उपसर्गपूर्वकम् उदको भवति अर्थात प्रचुरमात्रेण यत्र जलम एव दृश्यते तदेव समुद्रः इति उच्यते। समुन्नतीति वा, सम उपसर्ग उन्नतीति वा अर्थात तरंगायते, उन्नत अवन्नत इति तरंगानां यत्र आगमनं गमनागमनं भवति स एव समुद्रः। अतएव सायणाचार्याणां कथनमस्ति, समुद्रस्य एतावताः अर्थाः सर्वेपि भवितुम् अर्हन्ति। अतएव एकस्यैव शब्दस्य अनेन प्रकारेण भिन्नभिन्नरूपेण निर्वचनं भवति इति आचार्याणां कथनमस्ति। अनेन प्रकारेण पंचप्रकारेण निर्वचनं समुद्रस्य भवति। कथं समुद्रः कस्मात् तर्हि पंचप्रकारेण निर्वचनं कृत्वा आचार्येण समुद्रः कथं कस्मात् समुद्रः कस्मात् इति सिद्धम् अत्र कृतमस्ति। तादृशं निर्वचनं यत् शास्त्रं करोति तदेव निरुक्तं शास्त्रम् इति अस्माभिः वक्तुं शक्यते। अतएव वैदिक छात्रैः अवश्यमेव इदं निरुक्तशास्त्रम् अवश्यमेव पठनीयं। कारणं वैदिकमन्त्रेषु बहवः क्लिष्टाः शब्दाः आगच्छन्ति। क्लिष्टशब्दानां केन प्रकारेण अर्थग्रहणं कर्तव्यं, केन प्रकारेण तस्य निर्वचनं कर्तव्यम् इति सर्वम् अस्मिन् निरुक्तशास्त्रे यास्काचार्येण प्रतिपादितमस्ति। अवश्यमेव मम इदं व्याख्यानं श्रुत्वा सर्वेपि विद्वांसः प्रमुदिताः भविष्यन्त्येव। कारणं केन प्रकारेण कथं च निर्वचनं कर्तव्यम्, एवं निरुक्तशास्त्रस्य निर्वचनस्य का प्रक्रिया वर्तते, एवं निरुक्तशास्त्रं किम् अस्ति इति सर्वम् अत्र मया प्रतिपादितमस्ति। अनेन प्रकारेण सर्वेषां शब्दानां निर्वचनं कर्तुं वयं प्रभवामः, वयं कर्तुं समर्थाः भवामः। किञ्चिदेव समयाभावात् मया अत्र केचन एव शब्दाः गृहीताः सन्ति। एवं का प्रक्रिया निर्वचनस्य वर्तते, एवं कथं च निर्वचनं भवति इति सर्वं प्रदर्श्य विरमामि। जयतु संस्कृतं, वदतु संस्कृतम्।